राजोगुंषितारिजतो ओमिषेत्वाध्येत्ता वायवस्तो वायवस्तदेवो वत्सविताः रामभयदुष्टेच्छतमाय कर्मण आप्यायत्वदक्षिधा देवभागमूर्धत्वदे भजत्वदे प्रजापतेर्नमेव अयक्षा भावत्तेरदेशतमागजगोदो रुद्रस्य हेतिः भवेवोमणक्तुर्वास्मिन् कौपदो स्यादवक्वेजव చాలు మొత్తం మీద రావడండి మరి దాంట్లో లేదని కొంచెం నన్ను అన్నారు మరి వచ్చిందా వసోంతాయజ్ఞాయ హేవేత ఎంత కష్టమే అజ్ఞాయ హేవేతరే గుణానాహ్యధాతరే విహాతాదస్య భరేషే ఓం అజ్ఞాయ హేవేతరే గుణానాహ్యధాతరే निहोतादस्ते मरीषि ओम मधुवाता अतायते मधुक्षरन्ति सिन्धवः मात्रेण संकोषति मधुरक्तमगोधति मधुमत्तार्थ्यमगुम्रजः मधुद्योर्नपिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः यन्मधुनो मधुव्यो मधुमन्नाद्यं वीर्यो तेनाहो मधुनो मधुवीर परमेनान्नाद्येन वीर्येण परमो नाथो मधव्योसानि तेजदेत्वा श्रीविदते फलायान्नाद्या प्राश्चामि योगे योगे तवत्परं वादे वादे हवामहे सकालीन्द्रमोदरे ॐ तत्संयो रावणीमहे गातो यज्ञपतरे दैवे स्वस्तिरस्तुनः सत्यर्वारजेभ्यः ऊर्ध्वन्यगातुमेधजो शन्नाहस्तुद्यपदे षड्चतुष्पदे ॐ शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षर सहस्रपाद सभोगवित्कृतवत्त्वः अध्यतिस्तद्गजाङ्गुरो पुरुषदेवेधगोदर्वो यद्धोनो यत्सभोजनो कृतामृतत्वस्येसानः यदन्नेनातिरोहति एतावारस्य महिमा अतोऽध्यायागुच्चपूरितः पादोऽस्तेहाभवात्पुनः ततो विश्वन्यग्रामदो शासनानतने अभि तस्माद्भिरामजायत विराजो अधिपूरितः सजातो अत्यरिच्यत पश्चात्कूर्मदो गुरः यद्भविषेण हरितः देवादक्षमतनुहतः वदन्तो अस्याभिराज्यवो ग्रीष्मयद्धत्तरत्तवे सप्तास्यादन्तरितजः त्रिसप्ततमिः कृताः देवायज्ञं तन्वानः अभक्तं गुरुजम्बतो तं यज्ञं बलेः प्रोक्षन् पुरुषो जातमकृतः तेन देवा अयजन्त साध्यार्तयस्तये तस्माद्यज्ञात् सर्ववृतः ततः सामान्यधरे छन्दा भग्नालकमणि छन्दागोषिधरे तस्मात् यदस्तस्मादजायत तस्मादजायन्त एके च भजाततः गावो हरिक्षणे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं जगतो कलिता विकल्पयन् मुखङ्गमस्य गोबाहो कावो रूपादावुच्यते ब्राह्मणोऽस्तु मुखमापेत् बाहुराज नलूరు కలిపి పట్టుపోయింది बाहुरूपादावुच्यते ब्राह्मणोऽस्तु मुखमासेत् बाहुराजन्यकृतः पूर्वोदसत्यर्थैस्यः पद्यागो गोत्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रस्य अग्निश्च प्राणाद्वायुरजायत नाभ्या आदिरन्तरिक्षो शीर्षाद्योत्समवर्तत पद्यां भोमेतिसत्तोत्रात् तथा लोकागो अकल्पयन् वेदाहमेतो पुरुषो महान्तो आदित्यवरो नमदस्तु पारे सर्वाणि रूपाणि विदत्य देवः नामानि गत्वा अभिगतं यथास्ते दाता पुरस्तात्युपदाचार चक्रप्रविद्वान् वेदत्रिदत्रः त्वमेवं विद्वान् अमृतयः भवति नान्यः पन्था विच्यते राजा प्रजापतिस्तरति गर्भे अन्तः अजायमानो भवता विजायते